ब्रह्मयज्ञः
ॐ ऋतं च सत्यं चावेत्तपसत्यदायत ततो रक्तदायत ततः समग्राणवः समग्राणवानरसंवत्सरादायत अहोरात्राणि विदधद्भिस्तस्यमिदतो वसे सूर्याचन्द्रमसो भातायता पूर्वमकल्पयत नवं जगदवञ्चान्तरिक्षमदस्वः ॐ सन्नो देवैरविष्टयः भवन्तु पेतये संयोरविस्रवन्तु नः ॐ प्राचेरग्निरधिपतिरसितो रक्षितादित्या इषवः तेभ्यो नमोऽधिपतिभ्यो नमः रक्षितृभ्यो नम इषभ्यो नम एभ्यो अस्तु यस्मान् दृष्ट्यं मयस्तं बोलं मे दक्षिणादगन्धोऽधिपतिस्थिरश्चिराजेरक्षितः पितर इषवः तेभ्यो नमोऽधिपतिभ्यो नमः रक्षितृभ्यो नम इषभ्यो नम एभ्यो अस्तु यस्मान् दृष्ट्यं मयस्तं बोलं मे प्रदेशेरिक्वरुणाधिपते प्रियाको रक्षित नमिषवः तेभ्यो नमोऽधिपतिभ्यो नमः रक्षितृभ्यो नम इषभ्यो नम एभ्यो अस्तु यस्मान् दृष्ट्यं मयस्तं बोलं मे उदेजेरिक्ष्वामाधिपतिस्वजो रक्षितास्तनिरिषवः तेभ्यो नमोऽधिपतिभ्यो नमः रक्षितृभ्यो नम इषभ्यो नम एभ्यो अस्तु यस्मान् दृष्ट्यं स्वयं स्मस्तं बोलं मे दद्मः ध्रुवादिग्विष्णुरधिपतिः कल्पासग्रेव रक्षितां वेरुद इषवः तेभ्यो नमोऽधिपतिभ्यो नमः रक्षितृभ्यो नम इषभ्यो नम एभ्यो अस्तु यस्मान् दृष्ट्यं मयस्तं बोलं मे ऊर्ध्वादिगृहस्पतिरधिपतिः शुक्रो रक्षितः वर्षमिषवः तेभ्यो नमोऽधिपतिभ्यो नमः रक्षितृभ्यो नम इषभ्यो नम एभ्यो अस्तु यस्मान् दृष्ट्यं मयस्तं बोलं मे अद्वयं तमसस्वरिस्मः पश्यन्त उत्तरं देवं देवत्रासोऽयमगन्धज्योतिरुत्तमम् पुरुत्यञ्जातवेदसं देवं वहन्ति केतवः दृशे विश्वायसोऽयम् चित्तं देवानामुदगादनेकं चक्षुर्मित्रस्य वरुणस्याग्नेः
आप्राज्यामप्रिलिवे अन्तरिक्षगं सूर्यात्मा जगदस्तस्तु सत्य स्वाहा तचक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत तस्येमशरदः शतं जीवेमशरदः शतं शृणुयामशरदः शतं तद्भवामशरदः शतमनेन स्यामशरदः शतं भूयास्य शरदः सदा भवस्वः तत्सवितुर्वरेण्यं भगवद्देवस्य धीमहि धियो यो नः प्रचोदयात् ईश्वरदयानि भवत्कृपयानेन स्वोपासनादिकर्मणा धर्मार्थकाममोक्षाणां सत्यसिद्धे भविन्नः नमः संभवाय च मय भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अथ देवयज्ञ अथ संकल्प पाठ
प्रभु आत्मिक बल कीजिए। यः शान्तिरन्तरिक्षं शान्तिर्पृथिवी शान्तिरापः शान्तिरक्षयः शान्तिः वनस्पतयः शान्तिरस्तेदेव शान्तिर्ब्रह्म शान्तिर्देव शान्तिर्शान्तिरेव शान्तिः सामा शान्तिरेधे शान्ति शान्ति शान्तिः जो है सर्वत्र विक्रम के मैया प्रभु रामचंद्र के जो है श्री कृष्ण महाराज के प्रभु अनंत के भारती देव अनंत के गौ माता का वेद की जोते ओम भजनता विज्ञानता ओम करणावना Very good. So,